नमस्ते शुभसन्ध्या। अद्य वयम् OSSTT विंशति एकविंशतिवर्षस्य छात्राणां कृते व्याकरणविभागात् एव प्रश्नान् आलोचनां कुर्मः। पुनश्च व्याकरणसन्दर्भात् कीदृशाः प्रश्नाः आगच्छन्ति, इतोपि विगतेषु वर्षेषु अर्थात् 2016, 2018, 2019 तम वर्षे के प्रश्नाः आसन्, एतेषु सर्वेषु विषयेषु वयं सम्प्रति चर्चां कुर्मः। अहं पूर्वमेव उक्तवान्, व्याकरणसन्दर्भात् बहु सरलाः प्रश्नाः आगच्छन्ति, अतः एतस्मिन् सन्दर्भे तथा कष्टकरं न भवति। अतः वयं सामान्यकष्टं कृत्वा व्याकरणविभागे कथं 10तः 10 अङ्कान् आनयामः, अस्मिन् विषये अपि चर्चां कुर्मः। अहं पश्यामि मम वीडियो सहस्रजनाः पश्यन्ति, किन्तु सर्वे लैक् न कुर्वन्ति। अतः मम एकं लघुनिवेदनम् अस्ति, भवन्तः सर्वे कृपया एतत् वीडियो लैक् कुर्वन्तु। अस्तु, इदानीं पश्यामः विगतेषु वर्षेषु व्याकरणसन्दर्भात् के प्रश्नाः आसन्, पुनश्च कस्मात् व्याकरणसन्दर्भात् के प्रश्नाः आयान्ति। यदा विगतवर्षस्य प्रश्नपत्रम् अहम् अवलोकनं कृतवान्, तदा अहं दृष्टवान् स्त्रीप्रत्यय, प्रकृतिप्रत्यय, कारकम्, अणत्वविधि, सत्त्वविधि, विशेष्य विशेषणं, शब्दरूपम्, एतेषु सन्दर्भेषु बहु प्रश्नाः आगच्छन्ति। यथा प्रतिवर्षं स्त्रीप्रत्ययसन्दर्भात् प्रश्नद्वयं, प्रकृतिप्रत्ययसन्दर्भात् प्रश्नद्वयं, कारकसन्दर्भात् अपि प्रश्नद्वयं, सत्त्वविधिः नत्वविधि एतत्सन्दर्भात् अपि प्रश्नद्वयं निश्चयेन आगच्छन्ति। एवं विकल्प इति नास्ति, निश्चयेन आगच्छन्ति एतस्मात् सन्दर्भात्। पुनश्च विशेष्य विशेषणं भवतु अथवा शब्दरूपं भवतु, एतस्मिन् उभयोः सन्दर्भात् अपि प्रश्नद्वयम् आगच्छन्ति। अतः वयं यदि एते सन्दर्भान् आधृत्य एतान् सन्दर्भात् अपि वयं यदि प्रश्नान् अवलोकनं कुर्मः, यथा स्त्रीप्रत्यय, प्रकृतिप्रत्यय, कारकं, सत्त्वविधि, नत्वविधि, एतेषु विषयेषु यदि वयं केवलं पठामः तर्हि अवश्यं 10तः 10 अङ्कान् प्राप्स्यामः। अस्तु, सम्प्रति वयम् अग्रे गच्छामः। प्रारम्भिकसमये 2019 तमवर्षस्य प्रश्नपत्रस्य अभ्यासं कुर्मः। प्रथमं शब्दमस्ति अत्र शुद्धवाक्यं चिनोतु। विशेष्य विशेषणसन्दर्भात् एव अयं प्रश्नः अस्ति। माता पूज्या, मातरः पूज्या, माता पूज्या, मातरः पूज्य। अत्र एवं कथनस्य अभिप्रायः अस्ति, विशेष्य यदि एकवचने अस्ति तर्हि विशेषणः अपि एकवचने भवेत्। अतः सम्यक् उत्तरम् अत्र भवति माता पूज्या। अत्र विशेष्य अपि एकवचने अस्ति, विशेषणं पदम् अपि एकवचने अस्ति। अग्रिमं प्रश्नं प्रति गच्छामः। अयं प्रश्नः अणत्वविधिसन्दर्भात् एव अस्ति। शुद्धरूपं चिनोतु। अणत्वविधि अनुसारं शुद्धरूपं चिनोतु। अत्र भवति अपराह्नः, अपराह्नः, अपराह्नम्, अपराह्नानि। अत्र समीचीनम् उत्तरम् अणत्वविधि, अर्थात् अण यत्र प्रयोगः अस्ति तत्रैव अणत्वविधि भवति। अतः समीचीन उत्तरं भवति अपराह्नः इति। अग्रिमः प्रश्नः अस्ति सत्त्वविधि इति सन्दर्भात् एव अस्ति। किम् अशुद्धं पदं धूलिसात्, अग्निसात्, आत्मसात्, भस्मसात्। समीचीनम् उत्तरम् अत्र भवति भस्मसात् इति। यतोहि भस्मसात् अयं पदः सत्त्वविधि इति नियमं न पालयति। अग्रिमं प्रश्नं प्रति गच्छामः। अयं प्रश्नः आगच्छति कारक इति सन्दर्भात्। पित्रा सह पुत्रः गच्छति। अत्र त्र इत्यस्य पुत्र इत्यत्र अकारस्य लोपः अभवत् टङ्कणकाले। पित्रा सह पुत्रः गच्छति 2019 तम वर्षस्य एव प्रश्नः अस्ति। सर्वे जानीमः सः इत्यत्र किम् अस्ति, रेखाङ्कितः अस्ति। सः इत्यत्र रेखाङ्कितः कदापि न भवति, पित्रा इति स्थाने एव रेखाङ्कितः भवति। अस्तु, अत्र वयं पश्यामः सः इति पदस्य प्रयोगः कदा भवति, तृतीयविभक्त्याम् एव भवति। यदा सः इत्यस्य पदस्य प्रयोगः भवति तदा सहार्थे तृतीया एवं समीचीनम् उत्तरं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। अत्रापि क्षम्यतां, रेखाङ्कितपदस्य लोपः जातः। दुष्टः शिष्टं क्रुध्यति। रेखाङ्कितपदस्थाने शुद्धपदं चिनोतु। अर्थं यत् पदं रेखाङ्कितः अस्ति सः पदम् अशुद्धम् अस्ति, तत्र शुद्धं पदं किं भवेत्। जानीमः वयं सर्वे अपि, अत्र धातुः अस्ति क्रुद् धातु। क्रुद् धातुयोगे सर्वदा चतुर्थी विभक्ति भवति।
कर्ता यस्मै क्रुध्यति तत्रैव चतुर्थी विभक्ति भवति। अतः अत्र समीचीनम् उत्तरं भवति शिष्टाय। शिष्टेनापि शिष्टेन उभयमपि तृतीय विभक्ति, शिष्टात् पंचम विभक्ति, अतः समीचीनम् उत्तरं शिष्टाय इति शुद्धम्। अग्रिमः प्रश्नः शब्दरूपसन्दर्भात् अस्ति। पितृशब्दस्य द्वितीया बहुवचने किं भवति? अत्यन्तः सरलः प्रश्नः, शब्दरूपसन्दर्भात् अस्ति। पितृशब्दस्य द्वितीया बहुवचने किं भवति? पितृशब्दस्य द्वितीया बहुवचने पितृन् इति शब्दः भवति। पितरः तु प्रथम बहुवचने, पितॄणां षष्ठी बहुवचने भवति, अतः समीचीनम् उत्तरं पितृन् इति भवति। इदानीं पर्यन्तं ये लैक् न कृतवन्तः कृपया ते लैक् कुर्वन्तु, निवेदनम् अस्ति। अग्रिमः प्रश्नः अस्ति तिङन्तपदम् अर्थात् किम्, अथवा तिङन्तपद कुत्र व्यवहारः भवति? तिङन्त इति शब्दस्य अर्थं किं प्रारम्भिकसमये जानीमः। यस्य पदस्य अन्ते तिङ् इति प्रत्ययः आगच्छति तत्र तिङन्तप्रत्ययः भवति। यथा तिप्तस्जि कुत्र व्यवहारः भवति? धातुः अनन्तरं यदा प्रत्ययस्य प्रयोगः भवति तदा किं भवति? क्रियापदं भवति। अतः तिङन्तपदं क्रियापदं, समीचीनम् उत्तरम्। अग्रिमः प्रश्नः घञप्रत्ययान्तः शब्दः कः? क्षम्यतां प्रकृतिप्रत्ययसन्दर्भात् एव अस्ति। घञप्रत्ययान्तः शब्दः कः? मुक्तिः, अत्र तीन् प्रत्ययस्य प्रयोगः अभवत्। पठनम्, अत्र ल्यूट् प्रत्ययस्य प्रयोगः अभवत्। पठयुक्त ल्यूट् पठनं। तथैव गम युक्तत्वा गत्वा, अत्र त्वा प्रत्ययस्य प्रयोगः अभवत्। तथैव रोगः, रुजुयुक्त घञ रोगः, अथवा अतः अत्र समीचीनम् उत्तरं भवति रोगः इति। घञ प्रत्ययान्तः शब्दः अत्र अस्ति रोगः। अग्रिमं प्रश्नं प्रति गच्छामः। अयं प्रश्नः अपि प्रकृतिप्रत्ययसन्दर्भात् एव अस्ति। पतन् इति शब्दं कथं सिद्धं भवति? पतियुक्त ल्यूट्, पतियुक्त शत्रु, पतियुक्त तबतु, पतियुक्त तीन्। ल्यूट् प्रत्यये यदा व्यवहारं भवति तदा भवति पतनं। तबतु प्रत्ययस्य प्रयोगे पतितवान् अथवा पतितवती। तथैव तीन् प्रत्ययस्य प्रयोगे पतति अथवा पतिति एवम् आगच्छति, स्मरणे कदाचित् न आगच्छति। तत् पतियुक्तशत्रु पतन्, अतः समीचीनम् उत्तरमस्ति अत्र पतन् इति भवति। अग्रिमम् अग्नि इति इत्यस्य स्त्रीप्रत्यये किं भवति? अग्नि इत्यस्य स्त्रीप्रत्यये किं भवति? अग्नि इत्यत्र स्त्रीप्रत्यये अग्नायि इति रूपं सिद्धं भवति। एते केचन प्रश्नाः आसन् 2019 तमवर्षस्य। अग्रे वयं 2018 तमवर्षस्य प्रश्नपत्रस्य अभ्यासं कुर्मः। इदानीं पर्यन्तं ये लैक् न कृतवन्तः कृपया लैक् कुर्वन्तु। गच्छति या सा का, स्त्रीप्रत्ययसन्दर्भात् अस्ति। गच्छति या सा का, गच्छन्ति इति सिद्धं भवति। गच्छन् पदस्य शत्रुप्रत्ययान्तपदम् अस्ति गच्छन्, तस्य स्त्रीरूपं भवति गच्छन्ति इति। अग्रिमः प्रश्नः अस्ति उपधा। उपधा शब्दस्य को अर्थः? उपधा अन्त्यात् वर्णात् पूर्ववर्णः भवति उपधा, अर्थात् अन्तिमवर्णस्य पूर्ववर्णः भवति उपधा। अतः समीचीनम् उत्तरं भवति अन्त्यात् वर्णात् पूर्ववर्णः इति। अयं प्रश्नः सत्त्वविधिसन्दर्भात् अस्ति। सत्त्वविधिसन्दर्भात् अयं प्रश्नः अस्ति। परिहिजुक्तकारः समीचीनम् उत्तरं किं भवति? परिहिजुक्तकारः परिस्कारः। अग्रिमं प्रश्नमस्ति विसर्गस्य स इत्यत्र प्रयोगं भवति अथवा परिवर्तनं भवति। सन्धि इति कुत्र भवति? सन्धि इति कस्यां विध्यामेव एतद् आगच्छति। पदविधि, वाक्यविधि, वर्णविधि, प्रत्याहारविधि। समीचीनम् उत्तरं ये जानन्ति लिखन्तु। सन्धि इति अत्र भवति वर्णविधेः एव भवति। अग्रे गच्छामः। अयं प्रश्नः अपि अणत्वविधिसन्दर्भात् एव अस्ति। मृग प्लस् इन किं भवति? मृग प्लस् इन किं भवति? मृगेण, मृगान्, मृगेण, मृगईन्। समीचीनम् उत्तरं ये जानन्ति ते अपि उत्तरम् अत्र लिखितुम् अर्हन्ति कमेण्ट् बाक्स् मध्ये। मृग प्लस् इन मृगेण, यतोहि ऋकारात् अनन्तरं यदि कदाचित् न आगच्छति तस्य अण इति वर्णे परिवर्तनं भवति। मृग प्लस् इन मृगेण। अग्रिमः प्रश्नः अस्ति पति पञ्चमी एकवचने किं भवति? पति इति शब्दस्य पञ्चमी एकवचने किं भवति? शब्दरूपसन्दर्भात् एव प्रश्नः अस्ति।
पतेः पत्युः पत्युः अत्र समीचीनम् उत्तरं भवति पत्युः इति। पत्युः इति शब्दम् उभयो पञ्चमी षष्ठी एकवचने पत्युः इति एव भवति। अग्रिमं प्रश्नं प्रति गच्छामः। इदं नपुंसकलिङ्गे द्वितीया बहुवचने किं भवति? शब्दरूपसन्दर्भात् एव अस्ति। इदं नपुंसकलिङ्गे द्वितीया बहुवचने किं रूपं भवति? इमान् इमाः इमानि अमूनि। ये जानन्ति उत्तरं लिखन्तु एव अत्र कामेण्ट् बाक्स् मध्ये। अत्र समीचीनम् उत्तरं भवति इमानि। इदं शब्दः अस्ति इदम् इमे इमानि इदम् इमे इमानि। नपुंसकलिङ्गः अस्ति अतः प्रथमविभक्ति यदस्ति द्वितीयविभक्ति अपि समाना एव अस्ति। अग्रिमं प्रश्नं प्रति गच्छामः। चतुर्स्त्रीलिङ्गे द्वितीयां किं भवति? चतुर्शब्दः अस्ति तस्य स्त्रीलिङ्गे द्वितीयविभक्त्यां किं भवति? चतुर्शब्दस्य द्वितीयस्त्रीलिङ्गे चतस्रः इति एवं सिद्धं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। अयं प्रश्नः अपि 2018 तमवर्षस्य एव वर्तते। इन्द्रस्य स्त्री का? इन्द्रस्य स्त्री का अर्थात् स्त्रीप्रत्ययसन्दर्भात् एव अयं प्रश्नः अस्ति। इन्द्रस्य स्त्री इन्द्राणी इति भवति। कदाचित् परीक्षाम् एवम् आगच्छति चेत् वयं लिखितुं शक्नुमः इन्द्रस्य देवी स्त्री अथवा मानवी स्त्री एवं प्रकारेण यदा आगच्छति तत्र वयं किञ्चित् सामान्यम् आलोचनं कृत्वा अथवा चिन्तयित्वा लिखितुं शक्नुमः। अत्र सामान्यरूपेण स्त्रीप्रत्ययसन्दर्भात् अस्ति अतः इन्द्रस्य स्त्री इन्द्राणी इति सूत्रं भवति। अग्रिमः प्रश्नः अस्ति सन्धिविच्छेदसन्दर्भात् एव अयं प्रश्नः वर्तते। तदा कन्य सन्धिविच्छेदं कुर्वन्तु। ततः युक्त आकर्ण्य तु न भवति, तथा युक्त आकर्ण्य अपि न भवति, तं युक्त आकर्ण्य तमाकर्ण्य इति भवति। अतः समीचीनम् उत्तरं तत् युक्त आकर्ण्य तदाकर्ण्य इति भवति। अतः अत्र समीचीनम् उत्तरमस्ति तत् युक्त आकर्ण्य तदाकर्ण्य। अयं प्रश्नः 2019 तमवर्षे एव अस्ति। अत्र प्रायः बहवः प्रश्नाः रिपीट् एव सन्ति अर्थात् 2016-18 तमवर्षे ये प्रश्नाः आसन् ते प्रश्नाः 2019 तमवर्षे अस्ति। अतः प्रारम्भिकसमये 2019 तमवर्षस्य प्रश्नपत्रस्य अभ्यासं जातम्। अनन्तरं 2018 तमवर्षस्य इदानीं वयं 2016 तमवर्षस्य प्रश्नपत्रस्य अभ्यासं कुर्मः। पति पञ्चमी एकवचने किं भवति? समानप्रश्नः 2018 तमवर्षे अपि आसीत्। पति पञ्चमी एकवचने पत्युः इति शब्दं सिद्धं भवति। इदं नपुंसकलिङ्गे द्वितीया बहुवचने किं भवति? समानप्रश्नः 2018 तमवर्षे अपि आसीत्। इदं शब्दस्य द्वितीया बहुवचने किं भवति? इमानि। अग्रिमं चतुर्शब्दस्य स्त्रीलिङ्गे किं भवति? द्वितीयविभक्त्यां चतस्रः इति रूपं सिद्धं भवति। अग्रिमः प्रश्नः इन्द्रस्य देवी स्त्री इन्द्रस्य स्त्री का एकपति करोतु। इन्द्रस्य स्त्री इन्द्राणी। अग्रिमं प्रश्नं प्रति गच्छामः। दशरथस्य कति पत्न्यः आसन्? दशरथस्य कति पत्न्यः आसन्? अयं प्रश्नः अपि स्त्रीप्रत्ययसन्दर्भात् एव अस्ति। दशरथे तिस्रः पत्न्यः आसन्। उपधा इत्यस्य कः पारिभाषिकः अर्थः अस्ति? उपधा इत्यस्य अन्त्यवर्णस्य पूर्ववर्ती वर्णः भवति उपधा। प्रायः समानप्रश्नः अपि 2018 पुनश्च 2019 तमवर्षे अपि आसन्। समानप्रश्नः अस्ति तदाकर्ण्य सन्धिविच्छेदं करोतु। तत् युक्त आकर्ण्यः तदाकर्ण्य। अतः पुनः न वदामि यतोहि एते प्रश्नाः पूर्वम् अहम् आलोचितवान्। अग्रिमः प्रश्नः अस्ति शुद्धपदं चिनोतु। अयं प्रश्नः अस्ति णत्वविधिसन्दर्भात् एव अस्ति। शुद्धपदं चिनोतु। सर्वाङ्गिणः सर्वाङ्गिनः सर्वाङ्गिणः सर्वाङ्गिणः। प्रायः हर्षै दीर्घै पुनश्च अण अण इत्यस्य एव प्रभेदम् अस्ति। समीचीनम् उत्तरं भवति सर्वाङ्गिणः इति। अग्रिमं प्रश्नं प्रति गच्छामः। शुद्धवाक्यं चिनोतु। प्रायः अयं प्रश्नः अपि विशेषणसन्दर्भात् एव अस्ति। जननी पूज्यास्पदा जननी पूज्यास्पदं जननी पूज्यास्पदा जननी पूज्यास्पदा। प्रायः अत्र बि पुनश्च अत्र किञ्चित् विकल्पानाम् अत्र तत्र अभवत्। जननी का जननी पूजास्पदा जननी पूजास्पदं जननी पूज्यास्पदा जननी पूजास्पदा।
समीचीनम् उत्तरं सरलमपि अस्ति पूज्यास्पदम्। अग्रिमः अथवा अन्तिमप्रश्नः अस्ति अधोलिखितेषु कुत्र स्वाभाविकं सत्त्वं भवति। सत्त्वविधि नियम परित्यज्य अपि कुत्र अथवा सत्त्वविधि नियमानुसारं कुत्र सत्त्वविधि भवति एवं प्रकारेण कश्चन स्वाभाविकम् अर्थात् सरलरूपेण सामान्यरूपेण कुत्र किं भवति सत्त्वविधि भवति। भाषते षण्मासाः विषमः कृष्णः। उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। अत्र समीचीनम् उत्तरद्वयम् अत्र भवति भासते पुनश्च षण्मासा एवं प्रकारेण विकल्पद्वयम् अत्र निर्धारितं भवति। इमे केचन प्रश्नाः आसन् विगतवर्षस्य एव। पुनश्च वयम् अग्रे अपि स्त्रीप्रत्यय पुनश्च सत्त्वविधि नत्वविधि प्रकृतिप्रत्यय इत्यादिषु विषये अपि अध्ययनं कुर्मः। तावत्पर्यन्तं विरमामि। जयतु संस्कृतं जयतु भारतं वदतु संस्कृतं वन्दे मातरं। धन्यवादः।